यन्तं मुनीनां भस्माभ्यङ्गं जटाभिः सुललितमुकुटं दिक्पटं दिव्यरूपं सह्याद्रौ नित्यवासं प्रमुदितममलं सद्गुरुं चारुशीलं श्रीपादः पातु मे पादावुरु सिद्धासनस्थितः कायाः दिगम्बरो गुह्यं नृहरिः पातु मे कटिं नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरा कृपालुः पातु हृदयं षड्भुजः पातु मे मुखं जिह्वां मे वेदवाक् पातु नेत्रे मे पातु दिव्यदृक् नासिकां पातु गन्धात्मा पातु पुण्यश्रवाश्रुते ललाटं पातु हंसात्मा शिरः पातु जटातरा कर्मेन्द्रियाणि पातीशः पातु ज्ञानेन्द्रियाण्यया सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्ताश्च पृष्ठतः पार्श्वतोऽग्रजः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचेन व्यास्तानं मे दिव्यदर्शनः राजतः शत्रुतो हिंसा दुष्प्रयोगादितो गतः दिव्यादिभयार्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र त्रिपुत्रपशुकिङ्करान् ज्ञातिंश्च पातु नित्यं मे अनसूयानन्दवर्धन श्रीगुरुचरणं शरणं शरणं दत्तगुरुचरणं शरणं शरणं साई चरणं शरणं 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 బాబా ఇటువైపుది ఇటువైపు కూడా బాగుంటుంది మాసం వైపులో బాగుంటుంది. Ini